ஓம் ஸ்ரீ குருப்யோ நமஹ. ஓம் ஸ்ரீ மகா பெரியவா போற்றி. தெய்வீக ஒளி அன்பர்கள் அனைவருக்கும் எனது நமஸ்காரங்கள். திருமலையில் வீற்றிருக்கும் ஸ்ரீ வெங்கடாஜலபதி சுவாமியின் அருளை நீங்கள் பெற்றாலே போதும், அந்த ஆபத் பாண்டவர் அநாத ரட்சகர் உங்களுக்கு அனைத்து செல்வத்தையும் வழங்கி ஆரோக்கியத்தையும் ஐஸ்வர்யத்தையும் வழங்குவார். அப்படிப்பட்ட ஒரு உன்னதமான ஸ்தோத்திரத்தை தான் நம்ம இன்னைக்கு பதிவில் பார்க்க போறோம். श्री अञ्जनशैलनाथस्तोत्रम्। पुलकिनिभुजमध्ये पूजयन्तं पुरन्ध्रीम् भुवननयनपुण्यं पूरिताशेषकामम् पुनरपि वृषशैले फुल्लनीलोत्पलाभम् पुरुषमनुभवेयं पुण्डरीकायताक्षम्। आजानसौहृदमपारकृपामृताब्धिम् अव्याजवत्सलमवेलसुशीलमाद्यम् आनन्दराशिमनुरागमयावरोधम् आराधयामि हरिमञ्जनशैलनाथम्। आताम्रपादमवदात सुवर्णचेलम् आपीनबाहुशिखरोज्ज्वलशङ्खचक्रम् आविस्मिताननममन्ददयाकटाक्षम् आराधयामि हरिमञ्जनशैलनाथम्। अप्राकृतावयवसंहितसन्निवेशम् आरूढयौवनमहीनकुमारभावम् अम्लानकान्तिमतिवाङ्मनसानुभावम् आराधयामि हरिमञ्जनशैलनाथम्। आशावकाशसमुदित्वरसर्वगन्धम् आस्वादयत्सुगमसर्वरसस्वभावम् आश्लेषगम्यसुखसंस्पृशनातिरेकम् आराधयामि हरिमञ्जनशैलनाथम्। आदर्शयन्तमतिसङ्कुचिताक्षिशक्तिम् आश्रावयन्तमखिलान् बधिरान् प्रकृत्या आभाषयन्तमभितो नतमूकवर्गम् आराधयामि हरिमञ्जनशैलनाथम्। आधावयन्तमतिमारुतमेव पङ्गून् आजानुलम्बिभुजयन्तमहोकुबाहून् अन्यांश्च कृत्तशिरसः प्रतिजीवयन्तम् आराधयामि हरिमञ्जनशैलनाथम्। आजन्मनिर्धनजनानलकेशयन्तम् अज्ञानपितृदशदेशिकदेश्ययन्तम् अह्नाय वन्ध्यमपि मर्त्यमवन्ध्ययन्तम् आराधयामि हरिमञ्जनशैलनाथम्। आबद्धकङ्कणमशेषशरण्यतायाम् आपत्सहायमपराधसहन्नतानाम् आसन्नसामगसुखालससूरिवर्गम् आराधयामि हरिमञ्जनशैलनाथम्। अध्यासितासनसरोजसनूपुराङ्घ्रिम् आमुक्तवीरकटकायतवृत्तजङ्घम् आश्चर्यजानुयुगमप्रतिमोरुकाण्डम् आराधयामि हरिमञ्जनशैलनाथम्। आवर्ति निम्ननिखिलाण्डनिदाननाभिम् आयामि दोर्विवरकेलिगृहावरोधम् आबद्धरत्नमयभूषभुजा चतुष्कम् आराधयामि हरिमञ्जनशैलनाथम्। अंसावलम्बि मणिकुण्डलकान्तगण्डम्। आविस्मितांशु मधुराधरबन्धुजीवम् आस्याब्जसौरभसमुत्सुकदीर्घनासम् आराधयामि हरिमञ्जनशैलनाथम्। अर्धेन्दुभास्वदलिकोल्लसदूर्ध्वपुण्ड्रम् आलोलनीलकुटिलालकचारुवक्त्रम् आविर्मयूखमणिचूडमहाकिरीटम् आराधयामि हरिमञ्जनशैलनाथम्। वादिभीतिकरार्येण रचिता भावबन्धतः शोभते वेङ्कटाद्रीशविषया स्तुतिरद्भुता। அன்பர்களே, ஆயுராரோக்கிய ஐஸ்வர்ய தனதானிய சொத்து மற்ற அனைத்து செல்வத்தையும் வழங்கக்கூடிய இந்த வெங்கடாஜலபதியின் ஸ்தோத்திரத்தை இன்று ஒரே ஒரு முறை கேளுங்கள். உங்கள் பிரச்சனைகள் அனைத்திலிருந்தும் விடுபட்டு சந்தோஷமான வாழ்வை பெறுவீர்கள். நன்றி. ஸ்ரீ குருப்யோ நமஹ. மகா பெரியவா திருவடிகளே சரணம். தெய்வீக ஒலி எங்கும் பரவட்டும்.